सदाशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां श्रुति स्मृति पुराणानां आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं। मूक पंचशति शतकम् ओन्न आर्या शतकम् कारण परचिद्रूपा काञ्चीपुरसीम्निकामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीनिलयं करदृतकोदण्डबाणश्रिणिपाशं कठिनस्तनभरणम्रम् कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चिनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखादारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्चायम् कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वं पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्निकुमारी काचन मोहयति कामजेतारं परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रा वयमणया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यम् इन्दुमौळेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानां श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चनकञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयाम् आद्यामारूढयौवनाटोपाम् आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चिगतम् गङ्गाधरपरतन्त्रम् शृङ्गाराद्वैततन्त्रसिद्धान्तम् काञ्चीरत्नविभूषाम् कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनां कम्पातीरचराणां करुणाकोरकितदृष्टिपाताणां केलीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम् आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरवलम्बे अधिकाञ्चिपरमयोगिभिः आदिमपरपीठसीम्नि दृश्येण अनुबद्धं मम मानसम् अरुणिम सर्वस्वसम्प्रदायेन अङ्कितशङ्करदेहाम् अङ्कुरितो रोजकङ्कणाश्लेषैः अधिकाञ्ची नित्यतरुणी अद्राक्षं काञ्चिदद्भुतां बालां मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते
मांसलकुचभारमन्दगमनेन मध्ये काञ्चिमणो मे मनसिजसाम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गहनदहनहोत्रमयीं अम्बुमयीं इन्दुमयीं अम्बाम् अनुकम्पम् आदिमामीक्षे लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पम् पीणस्तनभरमीडे मीणध्वजतन्त्रपरमतात्पर्यम् श्वेतामन्तरहसिते शाता मध्ये च वाङ्मनोतीता शीतालोचनपाते स्फीता कुचसेम्नि शाश्वती माता पुरतः कदानुकरवै पुरवैरिविमर्दपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीं पुण्याकापि पुरन्द्री पुङ्कितकन्दर्पसम्पदा वपुषा पुलिनचरी कम्पायाः पुरमतनं पुलकणिचुलितं कुरुते तणिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीमणिकम्पायाः तरुणिमसर्वस्वम् आद्यमद्राक्षं पौष्टिककर्मविपाकं पौष्पशरं सविदसीम्निकम्पायाः अद्राक्षम् आतयौवनम् अभ्युदयं कञ्चिदर्धशशिमौलैः संसृतकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविशिकं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीकेलनम् आदिममारुण्यभेदमाकलये उररीकृतकाञ्चीपुरीम् उपनिषदरविन्दकुहरमधुदाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीम् उपास्महे शम्भोः येन शिशुदीर्घलोचनम् येन ह परिपन्ति सन्ततं भजतां एकाम्रनाथ जीवितं एवं पददूरमेकमवलम्बे स्मयमाणमुखं काञ्चीम् अयमाणं कमपि देवताभेदं दयमाणं वीक्ष्य मुहुः वयमानन्दामृताम्बुदौ मग्नाः कुतुकजुषी काञ्चिदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारं कुलगिरिपरिबृढकुलैकमणिदीपे वीक्षे महि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायः सारसन्नाहं कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमिकं पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भम् कुट्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दं कुङ्कुमशोणैर्निचितं कुशलपतं शम्भुसुकृतसम्भारैः अङ्कितकचेन केनचित् अन्धङ्करणौषधेन कमलानां
अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम् ऊरीकरोमि सन्ततम् ऊष्मलपालेन लालितं पुंसा उपकम्पमुचितकेलनम् उर्वीदरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसंलापसारयातार्त्यम् पुञ्जितकरुणमुदञ्चित शिञ्जितमणिकाञ्चिकिमपि काञ्चिपुरे मञ्जरितमृदुलहासम् पिञ्जरतनुरुचिपिनाकिमूलधनम् लोलहृदयोऽस्ति शम्भोः लोचनयुगलेन लेह्यमाणायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटीवशम्वदीभूता पूरुषत्रितये त्रेधा पुरन्द्रिरूपा त्वमेव कामाक्षी बाधाकरीं भवाब्देहे आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः कलयाम्यन्तः शशधर कलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीटी निलयां वलयाङ्कसुन्दरीमम्बां शर्वादिपरमसाधक गुर्वाणीताय कामपीठजुषे सर्वाकृतये शोणिम गर्वायास्मै समर्प्यते हृदयम् समया सान्ध्यमयूकैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किं नु तादात्म्यम् जन्तोस्तव पदपूजन सन्तोषतरङ्गितस्य कामाक्षी वन्दोयति भवति पुनः सिन्दोरम्बस्सुबम्ब्रमीतिशिला कुण्डलिकुमारिकुटिले चण्डिचराचरसवित्रिचामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिदाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम् शिव शिव पश्यन्ति समम् श्रीकामाक्षि कटाक्षिताः पुरुषाः विपिनं भवनम् अमित्रं मित्रं लोष्टं च युवति बिम्बोष्टं कामपरिपन्ति कामिनी कामेश्वरि कामपीठमध्यगते कामदुगा भवकमले कामकले कामकोटि कामाक्षी मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकर शक्रकार्मुक चन्द्रसमाभां नमामि कामाक्षी अधिकाञ्चीकेलिलोलैः अखिलागमयन्त्रमन्त्रतन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरवि मण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी शम्पालता सवर्णम्
सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधशिराम् ऐक्षिपिपाशाङ्कुशधर हस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्ची निगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रित काञ्चीम् अतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्यां मूकोऽपि जटिल दुर्गति शोकोऽपि स्मरति यः क्षणं भवति एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारदौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलमवलम्बे परिणतिमतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्ने पञ्चाशदर्णकल्पित मदशिल्पां त्वां नमामि कामाक्षी आदिक्षण्मम गुरुराट् आदिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्टचापदण्डां नेदिष्टामेव कामपीठगताम् तुष्यामि हर्षितस्मर शासनया काञ्चीपुरकृतासनया स्वासनया सकलजगद्वासनया कलितशम्बरासनया प्रेमवती कम्पायां स्तेमवती यतिमनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां दुणोतु नः प्रतिभा यूनाकेनापि मिलद्देहा स्वाहा सखाय तिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्वसम्पत् कोशगृहं भाति काञ्चिदेशगतम् स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम् दग्धषडद्वारण्यं दरदलितकुसुम्बसम्भृतारुण्यं कलये नवतारुण्यं कम्पातटसीम्नि किमपि कारुण्यम् अधिकाञ्चिवर्धमानाम् अतुलां करवाणि पारणाम् अक्ष्णोः आनन्दपाकभेदाम् अरुणिमपरिणामगर्वपल्लविताम् बाणश्रिणी पाशकार्मुक पाणिममुं कमपि कामपीठगतं येणदर कोणचूडं शोणिमपरिपाकभेदमाकलये किं वा पलति ममान्यैः बिम्बादरचुम्बिमन्दहासमुखी संवादकरी तमसाम् अम्बाजागर्ति मनसि कामाक्षी मञ्चे सदाशिवमये परशिवमय ललितपौष्पपर्यङ्के अधिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यं रक्ष्योऽस्मि कामपीठी लासिकया गणकृपाम्बुराशिकया श्रुतियुवती कुन्तली मणि मालिकया तुहिनशैलबालिकया लीये पुरहरजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे
काञ्ची शरणे नतार्ति संहरणे मूर्तिमति मुक्ति बीजे मूर्नि सबकित चकोर साम्राज्ये मोदित कंपाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकं वेदमयीं नादमयीं बिंदुमयीं परपदोद्यदिंदुमयीं मंत्रमयीं तंत्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमतन पुण्यकोटि पुंजित कविलोक सूक्ति रसदाटी मनसि मम कामकोटि विहरतु करुणा विपाक परिपाटी कुटिलं चटुलं पृतुलं मृदुलं कचनयन जगन चरणेषु अवलोकितं अवलंबितं अधिकं पातटममेयमस्माभिः प्रत्यङ्मुख्या दृष्ट्या प्रसाद दीपांकुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेलिमं कमपि परशिवोल्लासं विद्ये विदातृविषये कात्यायनी कालिकामकोटिकले भारति भैरवि भद्रे शाकिनी शांभवि शिवे स्तुवे भवति मालिनी महेश चालिनी कांची केलिनी विपक्ष कालिनी ते शूलिनी विद्रुमशालिनी सुरजन पालिनी कपालिनी नमोस्तु देशिक इति किं शंके तत्तादृक्तवनु तरुणि मोन्मेषक कामाक्षी शूलपाणेः कामागम समय यज्ञ दीक्षायां वेतंड कुंभडंबर वैतंडिक कुचबरार्तमध्याय कुंकुमरुचे नमस्याम शंकरनयनामृताय रचयामः अधिकाञ्चितमणिकाञ्चन काञ्चीमधिकाञ्चि काञ्चिदद्राक्षम् अवनतजनानुकम्पाम् अनुकम्पाकूलमस्मदनुकूलाम् परिचितकम्पातीरम् पर्वतराजन्यसुकृतसन्नाहम् परगुरुकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणम् दग्धमदनस्य शम्भोः प्रतीयसीं ब्रह्मचर्य वैदग्धीं तव देवी तरुणिमश्रीं चतुरिमपाकोणचक्षमे मातः मदजलतमालपत्रा वसनितपत्राकराद्रितकणित्रा विहरति पुलिन्दयोषा गुंजाभूषा पणींद्रकृतवेशा अंकेशुकिनी गीते कौतुकिनी परिसरे च गायकिनी जयसि सविदेम्ब भैरव मंडलिनी श्रवसि शंखकुंडलिनी प्रणत जनतापवर्गा कृत बहुसर्गा ससिंह संसर्गा कामाक्षी मुदित वर्गा हतरिपुवर्गा त्वमेव सा दुर्गा श्रवण चलद्वेतंडा समरो दंडा दुता सुरशिकंडा देवी कलितांत्रशंडा धृतनरमुंडा त्वमेव चामुंडा उर्वी दरेन्द्र कन्ये दर्वी भरितेन भक्तपूरेण गुर्वीम् अकिञ्चनार्तिम् कर्वी कुरुषे त्वमेव कामाक्षी ताडितरिपु परिपीडन भयहरण निपुण हलमुसला क्रोडपति भीषणमुखी क्रीडसि जगति त्वमेव कामाक्षी स्मरमतन वरणलोला मन्मत हेला विलास मणिशाला कनकरुचि चौर्यशीला त्वमंब बाला कराब्जद्रुतमाला
विमलपटी कमलकुटी पुस्तक रुद्राक्ष शस्तहस्तपुटी कामाक्षी पक्ष्मलाक्षी कलित विपंची विभासि वैरिंची कुंकुमरुचि पिंगम अस्रक्पंकिलमुंडालिमंडितं मातः जयति तव रूपदेयं जपपटपुस्तकवराभयकराब्जं कनकमणिकलितभूषां कालाय सकलहशीलकान्तिकलां कामाक्षी शीलये त्वां कपालशूलाभिरामकरकमलां लोहितिमपुञ्जमध्ये मोहितभुवने मुदा निरीक्षन्ते वदनं तव कुचयुगलं काञ्ची सीमां च केऽपि कामाक्षी जलधि द्विगुणित हुतबह दिशादिनेश्वर कलाश्विनेय दलैः नलिनैर्महेशि गच्छसि सर्वोत्तर करकमलदलममलम् सत्कृतदेशिक चरणाः सबीजनिर्बीजयोग निःश्रेण्या अपवर्ग सौदवलभी आरोहन्त्यम्बकेऽपि तव कृपया अन्तरपि बहिरपि त्वं जन्तुततेरन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषि महिमानं कलमञ्जुलवागणुमित गलपञ्जरगतशुकग्रहौत्कण्ठ्यात् अम्बरदनाम्बरं ते बिम्बफलं शम्बरारिनान्यस्तम् जय जय जगदम्ब शिवे जय जय कामाक्षि जय जयाद्रिसुते जय जय महेश दयिते जय जय चिद्गगन कौमुदीदारे जय जय जगदम्ब शिवे जय जय कामाक्षि जय जयाद्रिसुते जय जय महेश दयिते जय जय चिद्गगन कौमुदीदारे आर्याशतकं भक्त्या पठताम् आर्या कृपा कटाक्षेन निःसरति वदनकमलात् वाणी पीयूषधोरणी दिव्या आर्याशतकं भक्त्या पठताम् आर्या कृपा कटाक्षेन निःसरति वदनकमलात् वाणी पीयूषधोरणी दिव्या इति आर्याशतकं सम्पूर्णं श्रीगुरुभ्यो नमः।